श्री गणेशाय नमः। दरिद्रनाशन श्री विष्णु स्तोत्रम्। नरं नृसिंहं नरनाथमच्युतं प्रलम्ब बाहुं कमलायते क्षणं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुलोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। श्रीलक्ष्मीनारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीसिद्धिदात्री स्तोत्रम्। सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात्
सिद्धिदा सिद्धिदायिनी वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहम् पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तु ते पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिलाक्षी सिद्धिदात्री नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तु ते विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोऽस्तु ते भुक्ति मुक्ति कारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोऽस्तु ते ओंकारः पातु शीर्षे माम् ऐं बीजं माम हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं माम नेत्रघ्राणौ कपोलचिबकौ हसौ पातु जगत्प्रसूते मां सर्ववदने नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुलोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं
नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम्। श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीसिद्धिदात्री स्तोत्रम् सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहम्। पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तुते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिलाक्षी सिद्धिदात्री नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तुते। विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोऽस्तुते। भुक्ति मुक्ति कारणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तुते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोऽस्तुते।
ओंकारः पातु शीर्षे माम् ऐं बीजं माम हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं माम नेत्रघ्राणौ कपोलचिबकौ हसौ पातु जगत्प्रसूते मां सर्ववदने नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुलोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम्
विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीसिद्धिदात्री स्तोत्रम्। सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं। सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहम्। पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तुते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिलाक्षी सिद्धिदात्री नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तुते। विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोऽस्तुते। भुक्ति मुक्ति कारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तुते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोऽस्तुते। ओंकारः पातु शीर्षे माम् ऐं बीजं माम हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं माम नेत्रघ्राणौ कपोलचिबकौ हसौः पातु जगत्प्रसूते मां सर्ववदने। नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायतीक्ष्णं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुलोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं
नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं बिलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति श्रीसिद्धिदात्री स्तोत्रम् सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहं पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तु ते पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिलाक्षी सिद्धिदात्री नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तु ते विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोऽस्तु ते भुक्ति मुक्ति कारिणी भक्त कष्ट निवारिणी
भवसागरतारिणी सिद्धिदात्री नमोऽस्तु ते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोऽस्तु ते। ओंकारः पातु शीर्षे माम् ऐं बीजं माम हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं माम नेत्रघ्राणौ कपोलचिबकौ हसौ पातु जगत्प्रसूते मां सर्ववदने। नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुनोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम्
अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीसिद्धिदात्री स्तोत्रम्। सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं। सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहम्। पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तुते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिलाक्षी सिद्धिदात्री नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तुते। विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोऽस्तुते। भुक्ति मुक्ति कारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तुते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोऽस्तुते। ओंकारः पातु शीर्षे माम् ऐं बीजं माम हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं माम नेत्रघ्राणौ कपोलचिबकौ हसौ पातु जगत्प्रसूते मां सर्ववदने। नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायतीक्ष्णं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुलोक्षितं
तं श्रीनिवासं प्रणतोऽस्मि केशवं। यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीसिद्धिदात्री स्तोत्रम् सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहं पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तु ते पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिलाक्षी सिद्धिदात्री नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तु ते
विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोस्तुते। भुक्ति मुक्ति कारिणी भक्त कष्ट निवारिणी भवसागर तारिणी सिद्धिदात्री नमोस्तुते। धर्मार्थ काम प्रदायिनी महामोह विनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोस्तुते। ओंकारः पातु शीर्षे मां ऐं बीजं मां हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं मां नेत्रघ्राणौ कपोलचिबकौ हसौः पातु जगत्प्रसूते मां सर्ववदने। नरं नृसिंहं नरनाथमच्युतं प्रलम्ब्य बाहुं कमलायते क्षणं सितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवं पुरस्कृतं पुण्यवतां परां गतिं सितीश्वरं लोकपतिं प्रजापतिं परम्पराणामपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं भोगे त्वनन्तस्य पयोदधौ सुरः पुरा हि शेते भगवान् नादकृत् शिरोधवीचिकणिकाम्बुलोक्षितं तं श्रीनिवासं प्रणतोऽस्मि केशवं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरेरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयान् समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं। श्रीलक्ष्मीनारायणाष्टकम् आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं
लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीसिद्धिदात्री स्तोत्रम्। सिद्धिगन्धर्वयक्षादैरसुरैरमरैरपि सेव्यमाना सदा भूयात् सिद्धिदा सिद्धिदायिनी। वन्दे वाञ्छितमनोरथार्थं चन्द्रार्धकृतशेखरां कमलस्थितां चतुर्भुजां सिद्धिदां यशस्वनीं। सुवर्णवर्णनिर्वाणचक्रस्थितां नवं दुर्गां त्रिनेत्रां शङ्खचक्रगदां पद्मधरां सिद्धिदात्रीं भजेऽहम्। पट्टाम्बरपरिधानां सुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां प्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां क्षीणकटिं निम्ननाभिं नितम्बनीं कञ्चनाभां शङ्खचक्रगदाधरां मुकुटोज्ज्वलां सुमेरमुखी शिवपत्नी सिद्धिदात्रे नमोऽस्तुते। पट्टाम्बरपरिधानां नानालङ्कारभूषितां नलिनस्थितानलिनाक्षी सिद्धिदात्री नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परमशक्ति परमभक्ति सिद्धिदात्री नमोऽस्तुते। विश्वकर्त्री विश्वभर्त्री विश्वहरती विश्वप्रीता विश्वर्चिता विश्वातीता सिद्धिदात्री नमोऽस्तुते। भुक्ति मुक्ति कारिणी भक्तकष्टनिवारिणी भवसागरतारिणी सिद्धिदात्री नमोऽस्तुते। धर्मार्थकामप्रदायिनी महामोहविनाशिनी मोक्षदायिनी सिद्धिदात्री रिद्धिदात्री नमोऽस्तुते। ओंकारः पातु शीर्षे माम् ऐं बीजं माम हृदये ह्रीं बीजं सदा पातु नभो गृहो च पादयोः ललाटकर्णो श्रीं बीजं पातु क्लीं बीजं माम नेत्रघ्राणौ कपोलचिबकौ हसौ पातु जगत्प्रसूते मां सर्ववदने।